बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागि व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। मंत्राणाम् उच्चारणं कुर्मः। प्रथममन्त्रतः अन्यच्छ्रेयोऽन्यदुतैव प्रेयः ते उभे नानार्थे पुरुषं सिनीतः। ते उभे नानार्थे पुरुषं सिनीतः। श्रेय आददानस्य साधु भवति तयोः श्रेय आददानस्य साधु भवति। हीयतेऽर्थाद्यवुप्रेयो वृणीते हीयतेऽर्थाद्यवुप्रेयो वृणीते। श्रेयश्च प्रेयश्च मनुष्यमेतः श्रेयश्च प्रेयश्च मनुष्यमेतः। तौ सम्परीत्य विविनक्ति धीरः तौ सम्परीत्य विविनक्ति धीरः। श्रेयो हि धीरोऽभिप्रेयसो वृणीते श्रेयो विप्रेयसो वृणीते। श्रेयो मन्दो योगक्षेमाद्वृणीते श्रेयो मन्दो योगक्षेमाद्वृणीते। तत्त्वं प्रियान् प्रियरूपांश्च कामान् सत्त्वं प्रियान् प्रियरूपान् अभिध्यायन्नचिकेतोऽत्यस्राक्षीः अभिध्यायन्नचिकेतोऽत्यस्राक्षीः। नैतां शृङ्कां वित्तमयीमवाप्तो नैतां शृङ्कां वित्तमयीमवाप्तो।
यस्यां मज्जन्ति बहवो मनुष्याः यस्यां मज्जन्ति बहवो मनुष्याः अस्माभिः एतस्यां द्वितीयवल्यां यमराजः विद्यादानात् पूर्वं नचिकेतसः परीक्षणं समाप्य इदानीं नचिकेतसः माध्यमेन अस्मान् सर्वान् अपि सः उपदिशन् अस्ति यत् जगति स्वाभाविकतया श्रेयः प्रेयसोः प्राप्तिः भवति ततः सविवेकं चयनम् इति अस्माकं कर्तव्यं भवति विशिष्य साधकस्य अतः श्रेयश्च प्रेयश्च इति उभयमपि सर्वेषां जीवानां मनुष्याणां पुरतः स्वाभाविकतया आगच्छतः परन्तु द्वयोः गतिः फलं भिन्नं भिन्नम् अस्ति भिन्नं भिन्नम् अस्ति इति एकं तु भिन्नं भिन्नं भवति चेदपि समानदिशि भवितुमर्हति परन्तु एतयोः फलं भिन्नं भिन्नम् अस्ति दिक् अपि भिन्ना एव अस्ति न केवलं दिक् भिन्ना अस्ति यथा दक्षिणं पश्चिमम् इति वदामः चेत् बहु भिन्नता नास्ति परन्तु पूर्वं पश्चिमम् इति वदामः चेत् महान् भेदः अस्ति द्वयोः विपरीत दिक् गमनं भवति एवं एतयोः फलयोः मध्ये अपि भेदः अस्ति परं पूर्वं यथा अस्माभिः तद्विषये चर्चितमस्ति इदानीं किञ्चित् सामान्यं विचार्य अग्रे गच्छामः व्यवहारे वयं भवामः अस्माकं किमपि एकम् उत्तरदायित्वं भवति परिवारः भवति पारिवारिकसदस्याः भवन्ति पितरौ भवतः माता पिता तयोः उत्तरदायित्वम् अन्येपि केचन भवेयुः एतानि सर्वाणि कार्याणि भवन्ति अतः तेषां सर्वेषां पोषणार्थं जगतः ये व्यवहाराः स्वाभाविकतया सन्ति ते अस्माभिः सम्पादनीयाः भवन्ति तत्र तु अन्या गतिः अपि नास्ति परन्तु तत् मध्ये कदाचित् किमपि ग्रन्थं पठामः किमपि पुस्तकं पठामः यदि स्वाभाविकतया आध्यात्मिकपरिवेशः अस्ति वातावरणमस्ति तत्र तु आध्यात्मिकग्रन्थानाम् अध्ययनं प्राप्यते परन्तु सर्वथा सर्वदा तथा न भवति अतः तत्र किञ्चन एकं प्रसिद्धं पुस्तकं यदि अस्माकं हस्तं प्रति आगच्छति तत् पठित्वा उदाहरणं यथा ऑटोबायोग्राफी ऑफ योगी एतादृशं किमपि पुस्तकं प्राप्तम् अथवा हिमालयस्य योगिनः सन्ति तद्विषये किञ्चन पुस्तकं प्राप्तं बाबाजी अथवा तेषां शिष्याणां महावतार बाबाजी अथवा तेषां शिष्याणां विषये किमपि पुस्तकं प्राप्तं गत कतिचन वर्षतः मिस्टर् एम् इत्यपि
तस्यापि एकं लिखितं पुस्तकं बहवः पठन्तः भवन्ति। एतेषां सर्वेषां कृते शास्त्रीयपरम्परया आध्यात्मिकं श्रवणं नास्ति, परन्तु ग्रन्थमेकं पठित्वा मनसि भावना उद्भूता भवति, काचित् इच्छा जागृता भवति। अहमपि ध्यानं करोमि, अहमपि ईश्वरदर्शनं करोमि, ममापि काचित् सिद्धिः भवेत् इति विचाराः भवन्ति। अस्माकमपि स्वाभाविकतया कदाचित् कुत्रचित् भागवती कथा अथवा पुराणादि श्रवणं कुत्रचित् आयोजितमस्ति, तत्र गच्छामः। तत्र गत्वा यदा वयं कथां शृणुमः, सप्ताहपर्यन्तं कथां श्रुत्वा प्रतिदिनम् एकः विचारः ईश्वरप्राप्ति ईश्वरदर्शनमिति मनसि ईश्वरप्राप्तिविषये इच्छा जागृता भवति। तदर्थं पूजा पाठः इत्यादिकं जप तप सर्वं कर्तुं वयं सिद्धाः भवामः। कुत्रचित् योगशिबिरम् अस्ति, योगकक्षां गच्छामः, तत्र गत्वा योगविषये सर्वं शृणुमः, योगः प्राणायामः तस्य अष्टाङ्गविषये श्रुत्वा आसनम् इत्यादिकं सर्वं पठितुं प्रयत्नं कुर्मः। योगद्वारा अष्टसिद्धयः प्राप्यन्ते इति अणिमा महिमा लघिमा इत्यादि सिद्धयः सन्ति, ताः सिद्धिः प्राप्तुम् इच्छाः भवन्ति, तदर्थं प्रयासः। कुत्रचित् कश्चन अस्ति ध्यानविषये बहु अधिकं वदति, ध्यानं करोति चेत् सर्वं सिद्धं भवति, तत्र श्रुत्वा गत्वा मनसि ध्यानविषये आकर्षणं भवति, ध्यानं कर्तुं चिन्तनं भवति। एवं यत्र यथा यादृशं वातावरणं भवति तत्र अस्माकं सर्वेषां मनः गच्छति। विशिष्य किंचित् अपि सात्विकता अधिका अस्ति चेत् निश्चयेन सः तदर्थं प्रयासमपि करोति। आहत्य एषा स्थितिः अस्ति श्रेयसः प्राप्त्यर्थम्। एवमेव यदा एतत् सर्वं समाप्य गृहम् आगच्छामः, तदा गृहे 15 कार्याणि भवन्ति। कतिचन दिनानि बहिः आस्म इति कारणतः बाह्यकार्याणि अपि बहूनि प्रतीक्षायां सन्ति, तेषाम् एकं लिस्ट् सूची भवति। तत्सर्वं दृष्ट्वा पुनः तस्मिन् अस्माकम् अनुरक्तिः भवति, वयं रक्ताः भवामः, तस्मिन् कर्मणि भवामः। आहत्य अस्माकं पुरतः श्रेयसः विषयाः यथा आगच्छन्ति, प्रेयसः विषयाः अपि आगच्छन्ति, अथवा प्रेयसः बाहुल्यं यथा भवति, तदा श्रेयसः यद्यपि बाहुल्यं न भवेत्, परन्तु ते विषयाः अपि सर्वे अस्माकं समक्षम् आगच्छन्ति एव। अतः कौटुम्बिकं, दैहिकं, मानसिकं, बौद्धिकं सुखं प्राप्तुं तद्विषयं प्रति अस्माकं सर्वेषां धावनं भवति इति सर्वसामान्यम् अस्ति, सर्वेषां कृते अस्ति। एतदर्थमत्र यमराजः अस्मान् सर्वान् किम् उपदिशति? श्रेयश्च प्रेयश्च मनुष्यमेतः। श्रेयः प्रेयः एतद्द्वयमपि मनुष्यं प्रति आगच्छतः एव, मनुष्यमेतः प्राप्नुतः। परंतु यथा हंसः नीरक्षीरविवेकद्वारा क्षीरं गृह्णाति नीरं त्यजति, तद्वत् यः विवेकी अस्ति, बुद्धिमान् अस्ति, सः विचारं करोति। विचारं कृत्वा तदनुसारं सः अग्रे स्वयात्रां निश्चिनोति। सामान्य व्यवहारे अपि वयं पश्यामः, वयं कुत्रचित् वस्तूनि क्रेतुं गच्छामः। मम महिलाभिः सह गमनस्य बहु अवसरः न प्राप्तः, न चेत् श्रूयते यदि महिलाः आपणं गच्छन्ति तर्हि शतशः आपणानाम् अवलोकनं कुर्वन्ति, अनन्तरमेव वस्तूनां क्रयणं। पुरुषाणां किञ्चित् समस्या अस्ति, तावत् धैर्यं न भवति, अतः यत्किमपि दृष्टं स्वीकृत्य आगच्छन्ति। परन्तु महिलाः तथा न कुर्वन्ति, एकैकं वस्तु सम्यक् परीक्ष्य आनयन्ति। सामान्यम् इति अस्माकं जीवने अस्ति। वयं गृहोपयोगी
गृह उपयोगी वस्तूनि अपि यदा आनयामः तत्रापि सम्यक् परीक्षणं कुर्मः, विचारं कुर्मः। तत्तु सामान्यम् एतदस्ति। सम्पूर्णस्य जीवनस्य विषये यदा विचारः करणीयः अस्ति तदा तत्र किमर्थम् अस्माभिः विचारः न क्रियते, किमर्थं विवेकः न क्रियते, तत् करणीयं भवति। अतः एतदर्थम् अस्माभिः चिन्तनं करणीयम् इति विचिन्त्य एव अत्र एतत् सर्वं यमराजः अस्मान् उपदिशन् अस्ति। केचन अंशाः इतोपि स्वाभाविकाः भवन्ति। देहः अस्ति, बुभुक्षा भविष्यति, पिपासा भविष्यति, आवरणाय वस्त्राणि आवश्यकानि, देहशुद्ध्यर्थं स्नानादि क्रियाः, मनः अस्ति, मनसः शान्त्यर्थं काश्चन क्रियाः, विचारः, ध्यानं, जपः, शुद्धाचरणं, शुद्धबुद्ध्यर्थम् अपि काश्चन क्रियाः। एतत् सर्वं स्वाभाविकम् अस्ति, करणीयं भवेत्, तद् आवश्यकम् अस्ति। परन्तु तेन सह कथं लक्ष्यम् अस्माकं भवेत् तदपि न विस्मर्तव्यम्। आवश्यकं कर्माणि भवन्तु, तेषु कर्मसु अस्माकम् आसक्तिः न भवेत्, अनुरक्तिः न भवेत्। यदावश्यकं तत् करणीयम्। परिवारपालनाय यावदावश्यकं तावत् करणीयं, तदेव करणीयम् इति नास्ति। समयस्य सम्यक् समायोजनं कृत्वा यत्र स्मः तत्र उपविश्य अपि आत्मचिन्तनं कर्तुं शक्यते इति विशेषम्। शक्यते सर्वं त्यक्त्वा अति उत्तमम्। परन्तु सर्वं दृष्ट्वा एव, एवमेव त्यक्त्वा न गन्तव्यम्। सर्वं द्रष्टव्यम्। यदि पृष्ठतः केचन सन्ति तेषां व्यवस्था अपि द्रष्टव्या। तेषां समस्या नास्ति, गन्तुं शक्यते। यथा वयं बहिर्गच्छामः, कानिचन दिनानि गृहस्य व्यवस्थां सर्वं कृत्वा गच्छामः। यदि सर्वदिननिमित्तं गन्तव्यमस्ति तर्हि सर्वदिननिमित्तं व्यवस्थां सम्पाद्य एव गन्तुं शक्नुमः इति सामान्यतः वयं वदामः। परन्तु द्वयोः मध्ये विवेकः अत्यावश्यकः इति एषा स्थितिः वर्णितः। एवम् उक्त्वा इदानीं यमदेवः, यमराजः नचिकेतसः प्रशंसां करोति। यत् इतिहासः नचिकेतसः यमलोकं प्रति आगत्य इदानीं यावत् एषः इतिहासः एव। कथं वासं कृतवान्, यमः कथं व्यवहारं कृतवान्, वरत्रयं दातुं कथम् उक्तवान्, प्रथमं द्वितीयं वरं प्राप्य तृतीय वरे यमराजस्य ननु न च अभवत्। अर्थात एतद् मास्तु, एतद् भवतु, एतद् मास्तु, एतद् भवतु, एतत् किमर्थम्, एतदेव किमर्थम्, एतत् प्राप्य किं करिष्यति, भोगं प्राप्नोतु, सुखं प्राप्नोतु इति सर्वम् उक्तम्। एतत् सर्वम् उक्त्वा अपि नचिकेतसः चलनं न अभवत्। अतः इदानीं सः तान् विषयान् स्मृत्वा प्रशंसां कुर्वन् अस्ति। नचिकेतसः प्रशंसा मन्त्रं पठामः। सत्वं प्रियान् प्रियरूपांश्च कामान् अभिध्यायन् नचिकेतोऽत्यस्राक्षीः अभिध्यायन्नचिकेतोऽसाक्षीः नैतां शृङ्कां वित्तमयीमवाप्तो नैतां शङ्कां वित्तमयीमवाप्तो यस्यां मज्जन्ति बहवो मनुष्याः
यस्यां मज्जन्ति बहवो मनुष्याः तत्त्वं तत्त्वं प्रियान् प्रियरूपांश्च प्रियान् रूपांश्च कामान् अभिध्यायन् नचिकेतो ऋषीः नैतां शृङ्गां विनिमयीमवाप्नोत् यस्यां मज्जन्ति बहवो मनुष्याः सः त्वं प्रियान् प्रियरूपान् च कामान् अभिध्यायन् नचिकेतः अत्यस्राक्षीः न एतां शृङ्गां वित्तमयीम् अवाप्तः यस्यां मज्जन्ति बहवः मनुष्याः। इति पदच्छेदः। अन्वयं पश्यामः। हे नचिकेतः, द्वितीये चरणे अस्ति मंत्रस्य। हे नचिकेतः, सः त्वं प्रियान् प्रियरूपान् च कामान् अभिध्यायन् अत्यस्राक्षीः एतां वित्तमयीं शृङ्गां न अवाप्तः यस्यां बहवः मनुष्याः मज्जन्ति। इति अन्वयः। हे नचिकेतः इति संबोधनमस्ति। सः त्वं इति पूर्वं नचिकेतसः विषये यमराजः प्रशंसां कृतवान् आसीत्। त्वं धीरः अस्ति, कश्चन धीरः एव एवं निर्णयं करोति इति तं विषयं स्मरन् इदानीं सः त्वम् इति सम्बन्धं योजयति। तादृशः धीरः त्वं, हे नचिकेतः, तादृशः धीरः त्वम्, अर्थात त्वं तु धीरः एव न मन्दः इति शिष्यस्य स्तुतिं कुर्वन् अत्र पदप्रयोगं करोति सः त्वम् इति। तो सः त्वं प्रियान् प्रियरूपांश्च कामान्। कामान् द्वितीयान्तं बहुवचने अस्ति, प्रथमान्तं कामाः। कामाः अर्थात विविधाः कामनाः स्त्रीलिंगे, कामाः पुल्लिंगे। विविधाः कामनाः। कामनाः इत्युक्ते इच्छाः, अर्थात विषयान् प्राप्तुम् इच्छाः। विविधान् विषयान् प्राप्तुं बहव्यः इच्छाः जनानां सर्वेषां भवन्ति। भवतः पुरतः अपि मया बहवः विषयाः पुरस्थापिताः उक्ताः। तान् सर्वान् अपि विषयान्, ते विषयाः कीदृशाः आसन्? प्रियाः प्रियरूपाश्च। प्रियाः इति कथनेन इहलोक परलोक सर्वेषां विषयाणां यद्यपि समावेशः भवति, तथापि प्रियरूपान् इति यदा वदति तदा प्रियाः इत्युक्ते ये सम्बन्धद्वारा प्रियाः भवन्ति, यथा पुत्राः पुत्र्यः अन्ये सर्वे सम्बन्धिनः मित्राणि। प्रियरूपान् अर्थात येषां मुखं रूपं सौन्दर्यम् इत्यादिकं तत्र किमपि विशेषम्। अतः प्रियरूपान्। वयं पूर्ववृत्तं यदि स्मरामः तर्हि यमराजः आदौ पृथ्वीं, धनं, साम्राज्यं, सम्राट् पदवीं, चक्रवर्ती राज्यं, शक्तिः, सामर्थ्यम्, इंद्रियाणां सामर्थ्यम्, आयुष्यं, पुत्राः पौत्राः, पुत्रान् पौत्रांश्च वृणीष्व इति उक्त्वा तत्सर्वम्
उक्त्वा अनन्तरम् इमाः सर्थाः सतुर्याः इति वदति। अर्थात अप्सरसः प्रवृत्तयः एते ये सन्ति एतानपि नयतु। अतः तेषां कृते प्रियरूप शब्दस्य अत्र प्रयोगः अस्ति। प्रियरूपान् कामान् अभिध्यायन्, अभि उपसर्ग पूर्वकं ध्ययी धातुः अस्ति। सम्यक्तया ध्यानं करोति। अभि इत्युक्ते चतुर्दिक्षु सम्यक्तया पूर्ण रूपेण, ध्यायन् इत्युक्ते विचारयन्, सम्यक् विचारं करोति। सम्यक् विचारं कृत्वा नचिकेता कस्मिन् निर्णये आगच्छति? एते सर्वेपि विषयाः कीदृशाः सन्ति? किमपि कार्यं नास्ति, इन्द्रियाणां तेजः जरयन्ति। अतः एतान् विषयान् अहं नेच्छामि इति उक्त्वा यमराजः किं वदति? तत्सर्वम् अभिध्यायन् भवान् हे नचिकेतः त्वम् अत्यस्राक्षीः। अत्यस्राक्षीः इति अत्र सृज विसर्गे धातुः अस्ति। तुदादिगणे पठितः धातुः अस्ति, सकर्मकम् अस्ति। लुङ् लकारे एकवचने अस्राक्षीः भविष्यति। लुङ् लकारे मध्यमपुरुषे एकवचने अस्राक्षीः भविष्यति। अति उपसर्ग पूर्वकम् अस्राक्षीः, अत्यस्राक्षीः इत्युक्ते किम्? अर्थात् त्यक्तवान्। सृज विसर्गे धातुः अस्ति, त्यक्तवान्। सर्वान् अपि कामान् भवान् त्यक्तवान् इति। तान् सर्वान् कामान् त्यक्त्वा केवलम् आत्मज्ञानमेव इष्टवान् इति विशेषता। तत्स्मरन् सः अत्र यमराजः नचिकेतसः प्रशंसां करोति। पुनः किं वदति? एतां वित्तमयीं शृङ्कां न अवाप्तः। मम कंठे एषा या विराजमाना माला अस्ति, यस्याः विषये यमराजः बहु प्रसन्नः सन् कंठतः अवतार्य नचिकेतसे प्रयच्छन् उक्तवान्, कर्ममयी एषा माला अस्ति। अर्थात मालायाम् एकैका मणिः एकैकस्य कर्मणः ज्ञानं स्पर्शमात्रेण वदति, ददाति। केवलं कंठे यदि भवान् धृतवान् अस्ति तर्हि कति कर्माणि, केषां कर्मणां किं फलं, का गतिः इति पुस्तकादि पठनस्य आवश्यकता नास्ति। मणिद्वारा एव ज्ञानं प्राप्नोति। अतः तादृश एषा वित्तमयी माला। एतां वित्तमयीं शृङ्कां मालाम् अपि भवान् न अवाप्तः, न स्वीकृतवान् इत्यर्थः। यस्यां बहवः मनुष्याः मज्जन्ति, अर्थात यस्यां वित्तौ, धने, संपत्तौ, कर्मणः गतिद्वारा प्राप्यमाण ये विषयाः सन्ति, तस्मिन् तेषु विषयेषु सर्वेपि मनुष्याः मज्जन्ति। अर्थात तदेव प्राप्नुवन्तः भवन्ति अथवा प्राप्तुं प्रयत्नं कुर्वन्तः भवन्ति। तत्यक्त्वा अन्यत् किमपि चिन्तनस्य तेषां विचारः अपि मनसि न आगच्छति। एवं एतादृशं यदासीत् तदपि भवान् न स्वीकृतवान्। तेषां किंचिदपि तान् प्रति महत्व बुद्धिं भवान् न स्थापितवान् इति भवतः वैशिष्ट्यम्। एवं प्रकारेण अत्र यमराजः प्रशंसां करोति। भाष्यं पश्यामः। सत्वं पुनर्पुनर्मया प्रलोभ्यमानोऽपि तत्त्वं पुनः पुनर्मया प्रलोभ्यमानोऽपि
प्रियान् प्रियपुत्रादीन् प्रियरूपांश्च अप्सरसः प्रवृत्तिलक्षणान् प्रियान् पुत्रादीन् पुत्रादीन् प्रियरूपांश्च अप्सरस् प्रभृतिलक्षणान् कामान् अभिध्यायन् चिन्तयन् कामान् ध्यायन् चिन्तयन् तेषाम् अनित्यत्व असारत्वादिदोषान् तेषाम् अनित्यत्वासारत्वादिदोषान् हे नचिकेतः अत्यस्राक्षीः अतिसृष्टवान् परित्यक्तवान् असि हे नचिकेतः अत्यस्राक्षीः अतिसृष्टवान् परित्यक्तवान् असि अहो बुद्धिमत्ता तव अहो बुद्धिमता न एताम् अवाप्तवान् असि शृङ्काम् एताम् अवाप्तवान् असि शृङ्काम् शृङ्काम् श्रुतिम् कुत्सिताम् मूढजनप्रवृत्ताम् वित्तमयीम् धनप्रायाम् शृङ्काम् कुत्सितां मूढजनप्रवृत्तिमयीं धनप्रायाम् यस्याम् श्रितौ मज्जन्ति सीदन्ति बहवः अनेके मूढाः मनुष्याः यस्यां श्रुतौ मज्जन्ति सीदन्ति बहवः अनेके मूढा मनुष्याः सः त्वम् मंत्रस्य शब्दः अस्ति सः त्वम् पुनः पुनः मया प्रलोभ्यमानः अपि मया यमराजेन वारं वारं प्रलोभ्यमानः अर्थात प्रलोभनम् अहं दत्तवान् तथापि पुनः पुनः प्रलोभनम् वयं स्मरामः कतिवारं नचिकेतसः पुरतः एकं वाक्यम् उक्त्वा मुखं पश्यति सन्तुष्टिः न दृश्यते मुखे पुनः द्वितीयं पुनः तृतीयं पुनः चतुर्थं पुनः पंचमं कति विषयान् कति वस्तूनि किं किं यत् यत् किमपि जगति सुखाय भवितुम् अर्हति तत्सर्वम् उक्तवान् तान् एव विषयान् स्मृत्वा वदति पुनः पुनः प्रलोभ्यमानः अपि मया अहं वारं वारं प्रलोभनं कृतवान् तथापि सः त्वं तादृशः त्वं धीरः हे नचिकेतः प्रियान् प्रियान् इत्युक्ते पुत्रादीन् पुत्र आदिपदेन अन्य सर्वे संबंधिनः प्रियरूपांश्च अर्थात अप्सरः प्रवृत्तिलक्षणान् अप्सरसः प्रवृत्ति अर्थात अप्सरसः आरभ्य तत्र वाद्य सहितं यंत्र सहितं रथ सहितं इति सर्वम् उक्तमासीत् सरथाः सतूर्याः सतूर्याः इत्युक्ते वाद्य सहिताः सरथाः इत्युक्ते रथ सहिताः रथसहिताः यदि अप्सरसः भवन्ति तर्हि सारथिरपि भवति खलु अप्सरसः भवन्ति चेत् तासामपि सेविकाः सन्ति ताः अपि भवन्ति अर्थात् तावत् सर्वम् इति स्मारयन् वदति अप्सरसः प्रवृत्तिलक्षणान् कामान् विषयान् सर्वान् अविध्यायन् अविध्यायन् इत्युक्ते चिन्तयन् विचारं कुर्वन् तेषाम् अनित्यत्व असारत्वादि दोषान् किं विचारयन् किं विचारं कृतवान् किं विचारितवान् तेषाम् अनित्यत्व असारत्वादि दोषान् अर्थात ते विषयाः अनित्याः असाराः सन्ति किमपि सारं नास्ति इति सर्वं विचार्य हे नचिकेतः अत्यस्राक्षीः अत्यस्राक्षीः इत्युक्ते अतिसृष्टवान् त्यक्तवान् त्यक्तवान् इत्युक्ते
तु गृहीत्वा अनन्तरं त्यागः भवति। सः तु ग्रहणमेव न कृतवान्, अर्थात दूरतः त्यक्तवान्, केवलं श्रुत्वा एव त्यक्तवान्, किंचिदपि महत्त्वबुद्धिं न स्थापितवान् इत्यर्थः। इति एतं विषयं स्मरन् इदानीं नचिकेता नचिकेतसः विषये यमराजः तस्य उद्गारवचनं किमस्ति? अहो बुद्धिमत्ता तव। भगवान शंकराचार्यः यमराजस्य मुखतः आगतं शब्दं स्वीकृत्य वदति अहो बुद्धिमत्ता तव, अहो तव एषा बुद्धिमत्ता। अरे आश्चर्यं, भवान् तादृशः बुद्धिमान् अस्ति। जनाः तु अन्यूनम् एकवारं स्वीकुर्वन्ति, कतिचन दिनानि स्थापयन्ति, न आवश्यकम्। आपणिकाः अपि वदन्ति भवान् स्वीकरोतु, यदि सम्यक् नास्ति चेत् प्रत्यर्पयतु। इदानीम् एवमपि व्यवसायिनः सन्ति, नयतु, न रोचते चेत् प्रत्यर्पयतु, परिवर्तयतु, अन्यत् स्वीकर्तुं शक्यते। परन्तु सः अपि तादृशः बुद्धिमान् नास्ति, यतः एकवारं स्वीकरोति। एषः तु स्पर्शमपि न कृतवान्। यतः वस्तूनि एकवारं स्वीकुर्मः, स्पर्शं कुर्मः, तदा तद्विषये महत्त्वबुद्धिः भवति। अस्तु, सम्यक् अस्ति, भवतु। स्पर्शमपि न कृतवान्, दूरतः एव त्यक्तवान्। अतः अहो बुद्धिमत्ता तव हे नचिकेतः। अन्यदपि न एताम् अवाप्तवानसि। एताम् श्रृंकाम, श्रृंकाम अर्थात श्रुतिम, कुत्सिताम, मूढ़जन प्रवृत्ताम, वित्तमयीम, धनप्रायम। श्रुतिम, श्रृंकाम, श्रृंकाम अर्थात श्रुतिम इत्युक्ते कर्म द्वारा जगति शरणं भवति। अत्र एतस्यां मालायां तादृश मणयः सन्ति येषां द्वारा यैः भिन्न भिन्न यज्ञ यागादि कर्मणां बोधः भवति, तानि कर्माणि सम्पाद्य एतस्मिन् लोके देहं त्यक्त्वा अपरलोकं प्रति, ऊर्ध्वलोकं प्रति गमनं भवति। भिन्न भिन्न लोकाः सन्ति, भिन्न भिन्न परिवाराः सन्ति। नृत्य संगीतादि रुचिः अस्ति, तर्हि सा मणिः तादृशलोकं प्रति नयति। अर्थात गंधर्वलोक प्राप्त्यर्थं बुद्धिं ज्ञानं, बुद्धिं प्रेरयति, ज्ञानं प्रददाति। तेन ज्ञानेन गंधर्वलोक, तेन कर्मणा, ज्ञानद्वारा कर्म, तेन कर्मणा गंधर्वलोकं प्राप्नोति। गायकः, उच्चगायकः, श्रेष्ठकोटि गायकः भवति। तथैव गंधर्वलोके यथा गंधर्वाः सन्ति, तथैव अप्सरसः अपि सन्ति। अतः तत्र नृत्य संगीतादिकमपि तत्सर्वं तासां मध्ये स्थित्वा तादृक रूपं प्राप्यपि स्थातुं शक्नोति इति एकम् उदाहरणमस्ति। एवं स्वर्गलोकं देवरूपेण भवितुम् अर्हति। देवाः यथा भवन्ति तथा तद्लोकमपि प्राप्नोति इति अस्ति शरणम्। अर्थात एषा श्रृंका, एषा या माला अस्ति, श्रुतिं करोति, शरणं करोति, कुत्सितां मूढ़जन प्रवृत्ताम्, अर्थात भिन्न भिन्न रूप गतिं प्रापयति, तस्मात् उच्यते कुत्सिता इति। अत्र कुत्सितम् इत्युक्ते अस्माकं मनसि सन्देहः भवितुम् अर्हति। यथा कु, प्रादिषु कु इति प्रयोगः निंदनार्थं भवति, त्यागार्थं भवति। स्वर्गलोक प्राप्तिः, गंधर्वलोक प्राप्तिः, ब्रह्मलोक प्राप्तिः। किमर्थं कुत्सिता गतिः एषा? एषा तु दुर्गतिः नास्ति, सुगतिः अस्ति। कुत्सिता किमर्थम्? अत्र भगवान् भाष्यकारः कुत्सित पदार्थस्य प्रयोगं तदर्थं करोति यत् तत्सर्वं प्राप्य अपि अन्ततो गत्वा संसारे एव गतिः भवति। अतः संसार गतिरपेक्षया अत्र
कुत्सित पदस्य प्रयोगः कृतः अस्ति। कुत्सिता इति परमार्थदृष्ट्या विशिनष्टि कुत्सितम् इति। पूर्वं तु लोकदृष्ट्या एव प्रलोभनापेक्षया कुत्सिताम् इति उक्तम् इति आसीत्, परन्तु अत्र परमार्थदृष्ट्या उच्यते मूढजन प्रवृत्ताम्, अर्थात् के प्रवृत्ताः भवन्ति तादृशलोकान् प्राप्तुं, ये मूढाः सन्ति, मूर्खाः, बालबुद्धयः, ते तत्र गन्तुम् इच्छन्ति। अतः उक्तम् अत्र मूढजन प्रवृत्ताम्। वित्तमयीं, वित्तमयीम् इत्युक्ते धनप्रायाम्, अर्थात एकैकापि मणिः समृद्धिं प्रयच्छति, अतः धनप्रायाम्। धनप्रायाम् इत्युक्ते प्राचुर्ये, धनप्रायं प्राचुर्ये मयट् प्रयोगः अस्ति, धनप्रायाम्। अग्रे वदिष्यति अपि मूढा हि मुह्यन्ति वित्तमिति प्रमाद्यन्तं वित्तमोहेन इति उच्यते, अर्थात वित्तमोहेन ते तत्सर्वं प्राप्तुं प्रयत्नरताः भवन्ति इति मूढाः। तेषां विषये यस्याम् इत्युक्ते श्रुतौ मज्जन्ति सीदन्ति। श्रुतौ अर्थात एषा या गतिः माला स्वयमेव गतिरूपा अस्ति। एषा या गतिः अस्ति तस्यां गतौ मज्जन्ति सीदन्ति बहवः अनेके मनुष्याः इति। श्रुतौ मज्जन्ति सीदन्ति इति अत्र किञ्चित् अस्माभिः एषः शब्दः विचारयोग्यः अस्ति। श्रीमतां कुलेषु अवतीर्य भोगान् भुञ्जानाः एव, अर्थात एतेन कर्मणा तादृश ये श्रीमन्तः धनवन्तः जनाः सन्ति तेषां कुलेषु जन्म प्राप्नुवन्ति। तत्र जन्म प्राप्य तत्र परिश्रमम् अकृत्वा अपि प्रभूतं धनं, पूर्वजैः सम्पादितं धनम् अथवा राज्यं तेषां ते भोगं कुर्वन्ति। अतः तान् भोगान् भुञ्जानाः एव कर्माणि करवाम, वयं कर्मसु रताः भविष्यामः इति। पुनः मरणं प्राप्य मृत्वा च स्वर्गभोगान् अनुभवामः। उत्तमैः कर्मभिः स्वर्गलोक प्राप्ति भविष्यति। अतः स्वर्गलोकं गत्वा स्वर्गलोकस्य भोगं कुर्मः। ततः पुनः, यतः पुण्यकर्माणि एव सन्ति, स्वर्गलोके सर्वदा स्थातुं न शक्यते। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। मर्त्यलोकम् आगत्य पुनः श्रीमतां कुलेषु एव जन्म प्राप्नुमः। इत्युक्ते वयम् इदानीं कर्माणि कृत्वा धनिनां कुले जन्म भोगः, ततः पुनः स्वर्गं गत्वा स्वर्गतः पुनः आगत्य पुनः श्रीमतां धनिनां कुले एव जन्म इति विविधान् भोगान् अनुभवन्तः वयम् एवं कर्माणि अनुतिष्ठन्तः, अर्थात भिन्न भिन्नानि अनुष्ठानानि कुर्वन्तः वयं स्वर्गं व्रजाम, स्वर्गं गमिष्यामः इति। एवं दृढ़ अभिनिवेशाः तेषां भवन्ति। अतः धनभोग प्रचुर मार्गः एषः कर्म मार्गः, तस्मिन् मार्गे ते परिभ्रमन्ति इत्यर्थः। इति अर्थः अस्ति तस्यां यस्यां श्रुतौ मज्जन्ति सीदन्ति इति। बहवः मनुष्याः अर्थात मूढ़ाः एव, ते एवं ये चिन्तयन्ति ते वस्तुतः मूढ़ाः एव सन्ति। आहत्य अत्र यत् वक्तुम् इच्छति श्रुतिः यमराजः, तस्य तात्पर्यम् एतदेव अस्ति।
सामान्यतः जनानां पुरतः यदि किंचित आकर्षणं स्थापयामः तदा ते आकर्षणं प्राप्य तस्मिन् निमज्जन्ति, तत्र एव तिष्ठन्ति। आत्मज्ञानं प्राप्तुं तेषां मनसि प्रवृत्तिः न भवति। परन्तु भवान् कीदृशः अस्ति? तान् सर्वान् विषयान् अपि सम्यक् अभिध्यायन् अत्यस्राक्षीः त्यक्तवान्। इत्युक्ते यत् किमपि अस्माकं पुरतः अस्ति तद् विषये अस्माभिः विचारः करणीयः। तस्य वर्तमानं द्रष्टव्यम्। वर्तमानं तु दृश्यते, अतः तस्य पूर्वापर संबंधः द्रष्टव्यः। पूर्वापर विचारं कुर्मः चेत् इदानीं यद् हस्ते अस्ति पूर्वं तद् न आसीत्। कति दिनानि हस्ते भविष्यति? नष्टं भविष्यति, अनन्तरमपि हस्ते न भविष्यति। अतः दृश्यमानं यत् किमपि अस्ति तत् सर्वं कीदृशमस्ति? अनित्यम्। तस्य भोगद्वारा किं प्राप्यते? आरंभे सः भोगः अमृततुल्यः भवति, अर्थात सुखं प्रददाति इति भवति। अन्ते सः भोगः विषतुल्यः एव। एवं विचारं कुर्मः। विद्यारण्य स्वामिनः वदन्ति माण्डुक्यकारिकायाम्, आदावन्ते च यन्नास्ति वर्तमाने च तत्तथा। आदौ यत् नास्ति अन्ते च यत् नास्ति वर्तमाने अपि तद् नास्ति एव। अर्थात तदपि अनित्यमेव, अनित्यं तु न तिष्ठति इति अर्थः। एवं विचिन्त्य एव नचिकेताः अत्र उक्तवान्, शोभावामर्त्यस्य यदन्तकैतत् जरयन्ति इन्द्रियाणां तेजः इति तत्र उक्तवान् आसीत् नचिकेताः। एवं विचारं कृत्वा एव तेन तत्र उक्तमासीत्, ततः तत्सर्वं नचिकेतसा तिरस्कृतम् इति। एषा या वित्तमयी शृङ्खला इति माला, अस्माकं पुरतः माला नास्ति, परन्तु माला सदृशं बहुविधमस्ति। अस्माकं पुरतः यमराजः मालां न प्रयच्छति, यतः आवश्यकता एव नास्ति। यमराजेन तावत् कर्तुम् आवश्यकता नास्ति। अस्माकं पुरतः मालाः इत्युक्ते एकम् ऑफर पर्याप्तम्। बाय वन गेट वन, एकं लघु ऑफर अपि पर्याप्तम्। तावदेव न, पठनं कृत्वा सम्यक् उद्योगं कुर्मः। बालिका चेत् उत्तमः बालः, बालकः चेत् उत्तमा बालिका इति विचिन्त्य परिणयं कुर्मः। विवाहं कृत्वा जीवनं कुर्मः। अत्र जीवनस्य माला एव अस्ति, एकैका मणिः। व्यावसायिकदृष्ट्या एकं कार्यं करोति, अपरं कुर्मः। एकं फर्म आसीत्, सेकंड फर्म उद्घाटनं करोति, थर्ड करोति। धनसंवर्धनाय एकस्मिन् स्थापयति, पुनः अपरत्रपि योजयति, अपरत्रपि योजयति। कुसीदेन ये व्यवसायं कुर्वन्ति तेषां सम्यक् अनुभवः अस्ति। इदानीं कुसीदस्य वर्तमानरूपम् अस्ति शेयर मार्केट, वर्तमानरूपम् अस्ति तद्दृष्ट्या। इत्युक्ते एतत् सर्वमपि मालाः एव। विश्वामित्रस्य कृते मेनका आवश्यकी आसीत्, अस्माकं कृते मेनका न आवश्यकी, सामान्या अपि पर्याप्ता इति। अस्माकं पुरतः विद्यमानाः विषयाः बहवः सन्ति।
तेषु विषयेषु विद्यमानः सन् अपि यदि अस्माकं मनः शुद्धतया तिष्ठति तर्हि सः एव धीरः इति उच्यते। अस्माभिः धीर शब्दस्य व्याख्या पूर्वं कृता आसीत्। सर्वेपि विषयाः भोग्यस्य भोगपदार्थाः सर्वेपि विद्यमानाः सन्ति, सर्वसुविधाः सन्ति, तत्सर्वं तेषां मध्ये स्थित्वा अपि न विक्रियन्ते चेतांसि येषां ते एव धीराः इति धीर शब्दस्य व्याख्या कृता अस्ति। अतः अत्र वित्तमयी इति अर्थात ऊर्ध्वलोक इत्यादि प्राप्ति विषये अपि कथम इत्युक्ते सामान्यम् उदाहरणं पश्यामः चेत् एतानि यानि कर्माणि भवन्ति तेषां कर्मणाम् अर्थात कर्म उपासना इत्यादीनां फलं बहु दीर्घं भवति। लोकानुलोक फल प्रदात्री एषा माला अस्ति। भिन्न भिन्न लोकान् दापयितुं शक्नोति इति सामर्थ्यमस्ति। इहलोके तारतम्येन फलं ददाति अर्थात मनुष्यः सामान्यः अस्ति, धनिकः भवति, शक्तिसम्पन्नः भवति, राजा भवति, सम्राट् भवति। पृथिव्याः यानि यानि राज्यानि सन्ति, देशाः सन्ति, ते सर्वेपि तं नमस्कुर्वन्ति। इहलोकस्य चक्रवर्ती रूपेण तस्य पूजनम् इहलोके, पुनः ततः ऊर्ध्वलोकानामपि गतिः इत्युक्ते गन्धर्वलोकः, गन्धर्व स्वर्ग वरुण देवादि लोकानाम् उत्तरोत्तरं फलं प्राप्यते। तत्रापि कुबेर वायु इन्द्रादि देवानाम् उत्तरोत्तरं सुखं प्राप्यते। एवं सर्वश्रेष्ठं ब्रह्मलोक सुखं भवति, तदपि प्राप्नोति। एतत् सर्वमपि कर्मोपासनानां फलमस्ति। एतत् सर्वं प्राप्तुम् एतस्यां मालायां निहितमस्ति। अतः वित्तमयी माला एषा शृङ्गा इति तत्र पदस्य प्रयोगः कृतः अस्ति। वित्तमयी माला इत्युक्ते अस्माकं लोके तु माला, वित्तमयी माला इत्युक्ते एकैकम् अपि आकर्षणं वित्तमयी माला इव एव अस्ति। अस्माभिः एतस्मिन् लोके तथा एव चिन्तनीयं भवति। अतः अत्र पश्यतु, यमदेवः आहत्य किं किम् उक्तवान्? मया अग्निविद्या प्रदत्ता, उपासनाः उक्ताः, कर्म रहस्यमयी माला अपि प्रदत्ता, परं भवता सर्वमपि तिरस्कृतम्। अतः यस्यां मज्जन्ते बहवो मनुष्याः तत्रापि इत्युक्ते शास्त्राधिकृताः, दृश्यते वा? सम्यक् अस्ति। मध्ये किमपि जातमासीत्। अर्थात एतस्य वाक्यस्य तात्पर्यं किम्? बहवः मनुष्याः शास्त्रं पठन्ति, ते शृण्वन्ति, पूर्वजानां द्वारा शृण्वन्ति, व्याख्यानं शृण्वन्ति। तत्सर्वं श्रुत्वा अपि यदि तेषां तत्र गतिः नास्ति तर्हि का गतिः भवति? अस्तु, बहवः शृण्वन्ति, उदाहरणं यथा बहवः भगवद्गीतां पठन्ति, भगवद्गीतां पठित्वा कति जनाः आत्मनः कल्याणम् इच्छन्ति? प्रायः मया किं दृष्टं, भगवद्गीतां पठित्वा अहं सम्यक् भाषणं करिष्यामि इति विचिन्त्य भगवद्गीतायाः अध्ययनं कुर्वन्ति। सर्वेषां श्लोकानां कण्ठस्थीकरणं कुर्वन्ति। सर्वान् श्लोकान् कण्ठस्थीकृत्य अनन्तरम् अहं यत्र कुत्रापि कार्यक्रमः तत्र वदिष्यामि, वदामि, जनाः प्रशंसां कुर्वन्ति।
प्रशंसा प्राप्त्यर्थम भगवद्गीतायाः श्लोकानां कंठस्थीकरणम् उत आत्मनः कल्याणार्थम, व्याख्यानार्थम भगवद्गीतायाः पठनम् उत आत्मनः कल्याणार्थम। एवं सर्वेपि मनुष्याः प्रायः उपनिषदादि अध्ययनं कृत्वा अपि जगति एव रताः भवन्ति। वेदानां ज्ञानं प्राप्य अपि जगति एव रताः भवन्ति। एवं शास्त्राणि पठित्वा अपि ततः कश्चन एव विरलः मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये। यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः, कश्चिदेव तत्र प्राप्नोति इति अर्थः। एवं प्रेयचिन्तनात् तेषां बुद्धिरपि तथा अभ्यस्ता भवति येन श्रेयः स्मरणे अपि नागच्छति, बहु दूरे तिष्ठन्ति। यदि वयं वास्तविकतया प्रेयः किम् इति अवगच्छामः तदा प्रेयस्सु स्थित्वा अपि लक्ष्यं तु श्रेयः भवितुम् अर्हति निश्चयेन। जलकमलवत् तत्र स्थित्वा कालक्रमेण तद्दिनं दूरे नास्ति यदा प्रेयसा बहिः निर्गन्तुं शक्नुमः। अतः उच्यते जगति स्थित्वा अपि वयं तु लक्ष्यं अस्माकं लक्ष्यं तु परमेश्वरः एव भवतु। मनुष्यः इत्युक्ते पश्यतु, मज्जन्ति बहवो मनुष्याः। मनुष्यः अर्थात् यः मनुते। वयं मनुष्याः खलु, अतः मनुष्य शब्दस्य विचारः करणीयः। कः अर्थः? यः मनुते सः मनुष्यः। मनुते इत्युक्ते मननं करोति, चिन्तनं करोति। यदपि वयं कुर्मः तद् हितकरं वा अहितकरं वा इति सततं विचिन्त्य एव सर्वः प्रवर्तते। अस्माभिः सदा सर्वदा अस्माकं ध्येयः लक्ष्यं किं चिन्तनीयम् इति चित्वा, अतः मत्वा सीव्यति कर्माणि इति मनुष्यः इति व्याख्यायाम् उच्यते। मत्वा सीव्यति कर्माणि, मत्वा मननं कृत्वा कर्माणि सीव्यति इति मनुष्यः। एतदर्थम् अत्र उक्तम्। योगक्षेमात् वृणीते इति पूर्वमन्त्रे उक्तमासीत्। तद् यदहं प्राप्नुयाम इति योगस्य चिन्ता। प्राप्ते मया सहैव भवतु इति क्षेमस्य चिन्ता। योगः क्षेमः। योगक्षेमः इत्युक्ते अप्राप्तेः प्राप्तिः योगः, प्राप्तस्य रक्षणं क्षेमः। सह एव अर्थः अस्ति। अर्थात् ये विषयाः न सन्ति मम समीपे ते भवन्तु इति तद्विषयकं चिन्तनम्। इदानीं यत् प्राप्तमस्ति तस्य रक्षणं भवतु इति एव। अर्थात् योगक्षेमात् वृणीते इति तस्य अर्थः भवति। तदर्थं सः वर्णनं करोति। परन्तु यः विवेकी अस्ति, बुद्धिमान् अस्ति, तस्य चिन्तनं योगक्षेम विषयकं न भवति। एवं सर्वम् उक्त्वा अन्ततो गत्वा हे नचिकेतः, भवान् विवेकी धीरः, सर्वेषां योगक्षेमं तु परमेश्वरः वहति। तर्हि तदर्थं समयनाशनं किमर्थम्? वस्तुतः भवति अहं प्रसन्नोऽस्मि। एवं यमराजस्य तत्र नचिकेतसः प्रति उद्गारः, प्रशंसा। इतोपि अग्रे एतस्य विषयस्य अर्थात् अध्यात्मज्ञानस्य प्राप्त्यर्थं मनसि बहु उत्तमरीत्या निर्णयः भवेत्, सम्यक्तया विचारः भवेत्, निश्चयः भवेत्। तदर्थम् एषः विषयः यः अस्ति सः कथं महत्त्वपूर्णः, तदर्थम् इतोपि कतिचन मन्त्रैः यमराजः तस्य विषये वर्णनं करिष्यति। तदग्रे पश्यामः। ॐ पूर्णमदः
पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। नमस्ते स्वामीजी, धन्यवादः, प्रणमामि। धन्यवादः स्वामीजी। ओम। नमस्ते महोदयः। नमस्ते। किञ्चित् समयः अस्ति वा प्रश्नानां निमित्तं? आं वदतु। महोदय, भोजनपूर्वं नो चेत् निद्रायाः पूर्वम् उच्यते दैवस्मरणं करोतु, येन भोजनं प्रसादं भवति, निद्रा अपि योगनिद्रा भवति इति। एवमेव जागरणसमये इत्युक्ते निश्वासेन अपि कर्म भवति। तत् सर्वम् अनारब्धकर्म इव परिवर्तयितुं किमपि कोऽपि उपायः अस्ति वा? मम प्रश्नः सम्यक् अवगतं वा महोदय? न, कस्य निराकरणमिति न अवगतम्। निराकरणं नास्ति। इदानीं वयं केवलम् उपविश्य श्वासनिश्वासं कुर्मश्चेदपि कर्म भवति एव अस्माभिः, किल? तस्य पुनः तत् कर्म सञ्चितकर्म इव भवति। तत् सर्वम् अनारब्धकर्म इव परिवर्तयितुं यथा भोजनमन्त्रम् उच्यते, यथा दैवस्मरणं क्रियते निद्रायाः पूर्वं निद्रायाः परं, तथा किमपि कोऽपि उपायः अस्ति वा? न, यथा इति पृच्छति चेत् अत्र अस्ति अजपाजपम् इत्युक्ते यदि अस्माकं मनसि श्वासे श्वासे दत्तनाम स्मरन् इति दत्त संप्रदायवादिनः वदन्ति, अर्थात प्रतिश्वासं प्रभुस्मरणं। यथा भोजनात् पूर्वं प्रभुस्मरणं, जागरणानन्तरं शयनात् पूर्वं प्रभुस्मरणं, तथैव प्रतिश्वासमपि प्रभुस्मरणम् इति तया धिया अस्ति। यद्यपि प्रभुस्मरणम् एव अस्मान् मोक्षं प्रति अग्रे नयति। प्रभुस्मरणेन यदि प्रभुस्मरणं केवलं करोति, अन्यत् स्मरणं नागच्छति, तर्हि अन्य विषय कामनानामपि स्मरणं नागच्छति। अन्य विषय कामनाः यदि भवन्ति तर्हि प्रभुस्मरणं न भवेत्। अतः अव्यभिचारितया इति भगवद्गीतासु उच्यते, अव्यभिचारितया मम स्मरणम्। व्यभिचारः इत्युक्ते अन्यस्य स्मरणम्, अन्यस्य स्मरणं नास्ति, अव्यभिचारितया केवलं ममेव स्मरणम् इति प्रभुः वारं वारं वदति इति प्रभुस्मरण विषये। शास्त्रीय दृष्ट्या देहः, मनः, प्राणः, बुद्धिः एते सर्वे एकैकाः कोशाः इति उच्यन्ते। प्राणमय कोशः, श्वासोच्छ्वासः इति। एते सर्वेपि कोशाः, देहाः, इन्द्रियाणि सर्वमपि अनात्मक्षेत्रे सन्ति। आत्मा स्वयं न तु देहः, न प्राणाः, न इन्द्रियाणि इति बोधः अस्ति चेत् प्राणानां कर्माणि कुत्र भवन्ति? देहे, सूक्ष्मदेहे प्राणाः अपि एकः अंशः, एकं घटकं 17 अंशानां देहः अस्ति। सूक्ष्मदेहः, पंचज्ञानेन्द्रियाणि, पंचकर्मेन्द्रियाणि, पंचप्राणाः, मनः, बुद्धिः इति सूक्ष्मदेहः। अर्थात सूक्ष्मदेहः अपि अहम् आत्मा, अहं सूक्ष्मदेहः तु नास्मि
इति पृथक् चिन्तनं करोति चेत् तेषाम् आगत अनागत कर्मणां कोऽपि सम्बन्धः अत्र न भवति आत्मना सह इति ज्ञान रूपेण चिन्तनम्। भक्ति रूपेण क्रिया रूपेण चिन्तनं प्रतिश्वासं प्रभुस्मरणं। प्रतिश्वासं श्वासं स्वीकुर्मः प्रभुस्नाम अतिलघुनाम स्मरणमपि पर्याप्तम्। अतिलघुनाम इत्युक्ते ओम, ओंकारः इति तस्य वाचकः प्रणवः। सर्वेषां परमात्मनां वाचकः एकमेव नाम ओम। यदि सोपाधिकम् अर्थात उपाधि दृष्ट्या ये कश्चन अस्माकम् एकः देवः इति, यः अस्माकम् अधिष्ठात्री देवता इति अस्ति, तदा चेत् शिवः, रामः, राम राम स्मरणं, शिव शिव स्मरणं, कृष्ण कृष्ण स्मरणं, राधे राधे स्मरणं, एवं रूपेण स्मरणम् इति तेषां कर्मणां कृते अपि एषः उपायः अस्ति। अन्यथा तु देहः अस्ति, तद्देहः एव प्रारब्धम् इति उच्यते। तावन्ति कर्माणि सन्ति, तानि कर्माणि तु पुरतः भविष्यन्ति यावत् कालं देहः अस्ति। अतः तत्र मनसः विचारः, विवेकः तदेव प्राधान्यं भजति। दीप्ति भगिनी। अस्तु, भगवदर्पण भावः देवतार्पण भावः इत्यनयोः भेदः अस्ति वा महोदय? नास्ति भेदः। द्योतनत्वात् देवः, प्रकाशरूपकत्वात् देवः इति उच्यते। तद्देवेषु ब्रह्मा अपि देवः, विष्णुरपि देवः, शिवः अपि देवः। अतः शिवः महादेवः इति उच्यते। तेपि देवाः, ते सर्वेपि देवाः। तेषु देवेषु इन्द्रादि अपि देवाः। अतः कः इष्टदेवः इत्युक्ते मम भगवान्, मम इष्टः भगवान्, एतदेव मम इष्टदेवः। अत्र मम प्रश्नः अस्ति, यदा सगुणोपासना क्रियते तदा भगवत् भावना भावेन कर्तव्यं। यदि देवता भावेन कृतं चेत् तत् पुनः कार्य कारणब्रह्मलोकं न प्रापयति, पुनः अधः भूमौ एव आगन्तव्यम् अस्माभिः इति श्रुतम्। अतः पृष्टं भगवदर्पण भावः देवतार्पण भावः इति अनयोः भेदः इति। अस्ति। यस्य देवस्य भजनं कुर्मः तस्य देवस्य प्राप्तिः भवति। अतः सः देवः कस्मिन् लोके? यदि रामस्य भजनं कुर्मः साकेतलोकप्राप्तिः, साकेतधाम प्राप्तिः। कृष्णस्य भजनं कुर्मः गोलोकप्राप्तिः, गोलोकधाम प्राप्तिः। विष्णोः भजनं कुर्मः वैकुण्ठप्राप्तिः। शिवस्य भजनं कुर्मः कैलासप्राप्तिः इति उच्यते। ब्रह्मणः, ब्रह्माजी प्रजापति ब्रह्मणः हिरण्यगर्भस्य भजनं कुर्मः तस्य लोकस्य प्राप्तिः। तथैव यदि अग्नि इत्यादि देवानां भजनं कुर्मः तर्हि अग्निलोकस्य प्राप्तिः इति अभवत् वैयक्तिक सगुणोपाधि दृष्ट्या। यदि सर्वः अपि इत्युक्ते सर्वेपि उपाधयः एकः एव सगुणात्मक रूपेण यदि स्वीक्रियते मायापतिः, तदा तत्र अस्माकम् उपासना केवलम् इन्द्रादिलोक प्राप्ति पर्यन्तं सीमितं न भवति। तदा अस्माकम् उपासनायाः फलं ब्रह्मलोक प्राप्तिः भवति। अर्थात ब्रह्माजी हिरण्यगर्भः सह एव भिन्न भिन्न उपाधि दृष्ट्या अस्ति, देवानां दृष्ट्या सह एव। हिरण्यगर्भः अपि यद्यपि परमात्मा एव अस्ति, परन्तु परमात्मा साक्षात् उपाधि दृष्ट्या अत्र सृष्टिक्रमेण माया दृष्ट्या न उच्यते। माया दृष्ट्या हिरण्यगर्भः एव भिन्न भिन्न रूपेण अस्ति, ब्रह्मा एव भिन्न भिन्न रूपेण अस्ति।
अतः यस्य कस्यापि देवस्य यदि तया दृष्ट्या उपासना कृतः अस्ति एकः सगुणः परमात्मा इति तर्हि ब्रह्मलोकस्य प्राप्तिः भवति। अत्र तु अस्माकं मनसि कः देवः इत्युक्ते तस्य देवस्य उपाधिः, आकारः, गुणाः, तेषां चिन्तनं, तदाधारेण तत्तत् लोकप्राप्तिः इति। तत् अस्माभिः इत्युक्ते एकवारं तत्र गम्यते चेत् पुनः निवर्तनं न अस्ति वा नास्ति वा इति। तत्रापि द्विधा अस्ति। ब्रह्मलोकं विहाय इत्युक्ते अन्ये ये लोकाः स्वर्गादि लोकाः सन्ति तान् लोकान् यदि गच्छति तर्हि निश्चयेन प्रत्यागमनमस्ति। परन्तु यदा ब्रह्मलोकं गच्छति इत्युक्ते साकेतधामपि गोलोकधामपि वैकुण्ठधामपि कैलासधामपि एते सर्वेपि ब्रह्मलोक इव तादृशाः एव। तद् ब्रह्मलोकं यदा प्राप्नोति ब्रह्मलोके किमस्ति ब्रह्मणः आयुष्यस्य समाप्ति समये 100 वर्षाणि यदा समाप्तानि भवन्ति इत्युक्ते महाप्रलयः भवति तदा तस्मिन् समये ब्रह्मलोके विद्यमानाः सर्वे ये सन्ति तान् सर्वान् ब्रह्माजी स्वयं ब्रह्मात्मैक्य ज्ञानं महावाक्यबोधं कारयति। ते सर्वे ज्ञानिनः सन्ति केवलं तस्मिन् समये तद्बोधे तैः स्थातव्यम् इत्युक्ते तत्र यदि तेषां मनसि काचिदपि इच्छा नास्ति तर्हि ते सर्वे ब्रह्मणा सह एव मोक्षं प्राप्नुवन्ति। यदि किञ्चिदपि इच्छा अस्ति तर्हि ब्रह्मलोकं गत्वा अपि ते पुनः आगच्छन्ति। अतः भगवद्गीतायाम् उच्यते आब्रह्म भुवनान् लोकाः पुनरावर्तिनो अर्जुन। आब्रह्म ब्रह्मणः आरभ्य आब्रह्म सत्यलोकः एव अन्तिमलोकः अस्ति, ब्रह्मलोकः अस्ति। सत्यलोके एव साकेतधाम, सत्यलोके एव ब्रह्मणः वासः, सत्यलोके एव विष्णु वैकुण्ठं तत्सर्वं सत्यलोकः एव अस्ति। अतः तादृशस्थानं प्राप्य अन्ततो गत्वा इदानीं सृष्टेः महाप्रलयः इति तेषां बोधः अस्ति, ज्ञानमस्ति, ते ज्ञानिनः सन्ति। किञ्चित् इच्छा आकाङ्क्षा आसीत् किमपि प्राप्तुं सुखं भोक्तुं ब्रह्मलोकसुखं प्राप्तुम् इच्छा आसीत्, परमात्मरूपेण स्थातुम् इच्छा आसीत्, तस्मात् तत्तत् लोकम् अतः सारूप्यमुक्तिः सालोक्यमुक्तिः सा इत्यादि सर्वम् उच्यते। तत् प्राप्तं प्राप्य अनन्तरं महाप्रलय समये ते स्वस्वरूपे स्थिताः भवन्ति ब्रह्मैवास्मीति भावना, तदा ते मुक्ताः भवन्ति। यदि इतोपि ब्रह्मैवाहम् अस्मि परन्तु इतोपि किञ्चित् अस्ति चेत् ते प्रत्यागच्छन्ति पुनर्जन्म पुनः कर्माणि इति एव क्रमः अस्ति शास्त्रेषु। दीप्ति भगिनी। अस्तु, इत्युक्ते केवलं विग्रहाराधना क्रियते चेत् सत्यलोकमपि न प्राप्यते वा? कस्य विग्रहः इति द्रष्टव्यम्। तथा नास्ति। हाँ। इत्युक्ते आराधनासमये अस्माकं भावः कथं वर्तेत इति। इदानीं तद्रूपभावना भवेत्। विष्णु चेत् विष्णुरूप, विष्णुरूप मूर्तेः आराधना यदि क्रियते तदा अहं विष्णुः इति भावना भवेत् वा, नो चेत् विष्णुः भिन्नः अहं भिन्ना, सः उत्तमः अहं नीचः इति न सः भावना सा भावना योग्या नास्ति। अत्र किमस्ति विष्णुः इति चिन्त्यते खलु। इदानीं विष्णुः इति पदस्य अर्थः कः? व्यापकत्वात् विष्णुः, व्याप्नोति, यः वेवेष्टि सचराचरं स विष्णुः, सचराचरं संपूर्णं जगत् वेवेष्टि अर्थात व्याप्य तिष्ठति। वासनात् वासुदेवः, सर्वव्यापकत्वात् वासुदेवः इति वासुदेवस्य विष्णुपदस्य अर्थः अस्ति।
इदानीं सर्वव्यापकः विष्णुः अस्ति चेत् पुनः सः विष्णुः एकः एव अस्ति। यदि अपरः अपि कश्चन अस्ति चेत् तर्हि विष्णुः सर्वव्यापकः भवितुं नार्हति। यदि सर्वव्यापकः अस्ति अपरः अपि अस्ति तर्हि अपरः अपि विष्णुः एव अपररूपेण अस्ति। तदा अहं विष्णुतः पृथक् अस्मि चेत् एकः विष्णुः एकः अहम् इत्युक्ते मम किमपि अस्तित्वं यत् किमपि प्रतीयते मम रूपेण तद् अन्यत् किमपि न विष्णुमात्रम् एव अस्ति। अतः हिंदी भाषायां बहवः विद्वांसः उच्यन्ते मैं नहीं तू। राष्ट्रीय स्वयंसेवक संघस्य द्वितीय सरसंघचालकस्य वाक्यमस्ति मैं नहीं तू, अर्थात हे परमात्मा तू ही है, मैं नहीं हूं, मैं जैसा कुछ नहीं, जो कुछ भी मैं इति उच्यते तत्सर्वं त्वमेव। अतः उच्यते तत्त्वमसि, त्वं तदेव असि। तस्मात् वयं वदामः अहं ब्रह्मास्मि। अतः अहम् इति पृथक् किमपि तस्य नास्ति एव, पृथक् अस्तित्वमेव नास्ति। यदस्तित्वम् अहम् इति इत्यस्य अस्ति तदस्तित्वं परमात्मा एव इति। एवं रूपेण तत्र चिन्तनं करणीयं भवति। अतः सा उपासना अस्ति। तदेव सततं चिन्त्यते इति उपासना। प्रतिश्वासं सदा सर्वदा अहर्निशम् इति उपासना। अस्तु, धन्यवादः। ओम। स्वामीजी अत्र शृङ्कां स्मृतिम् इति अन्वयं कृतवन्तः भाष्ये। भवद्भिः उक्तं माला गतिरूपा अस्ति इति। इतोपि किञ्चित् विवरणं दातुं शक्यते वा? यमराजस्य कण्ठे एका माला आसीत्। मालायां बहवः मणयः, यथा मम कण्ठे रुद्राक्षमाला अस्ति। अत्र एकैकं रुद्राक्षं स्वीकृत्य माला रचिता अस्ति, तथैव एकैकां मणिं स्वीकृत्य तस्य माला आसीत्। इदानीम् एकैका मणिः एकैका एकैकं कर्म रहस्य बोधिका, एकैकस्य कर्म रहस्यस्य बोधिका एकैका मणि। अर्थात जगतः बहवः लोकाः, बहूनि सुखानि, तत्सर्वं प्राप्तुं तस्य पृथक् पृथक् ज्ञानम् अस्ति। ईश्वरं प्राप्तुम् इच्छति तर्हि ईश्वर विषये ज्ञानम्, ईश्वरस्य लोकं प्राप्तुम् इच्छति तर्हि तदर्थम् उपासनाः यज्ञयागादि, कुत्रचित् मन्त्रजापः पूजापाठः पर्याप्तः, कुत्रचित् यज्ञः करणीयः, पुत्रप्राप्तिः पुत्रेष्टियागः करणीयः। एवं एकैकस्य कर्मणः रहस्यं तत्र अस्ति। अतः सा माला यदि हस्ते अस्ति तर्हि सर्वेषां कर्मणां बोधः भवति। अतः तया दृष्ट्या यत् प्राप्तुम् इच्छति तत् कर्म करोतु, यज्ञयागादिकं करोतु। तद् यज्ञयागादिकं कृत्वा अन्ततो गत्वा तस्य फलं प्राप्तुं गतिः भवति। यत् कर्म कृतं, या इच्छा आसीत् तदनुसारं कर्म कृतं, तदनुसारं गतिः। यथा चंद्रलोक प्राप्ति इच्छा तर्हि चंद्रलोक गतिः, सूर्यलोक प्राप्ति इच्छा, नारायणलोक प्राप्ति इच्छा, ब्रह्मलोक प्राप्ति इच्छा, स्वर्गलोक प्राप्ति इच्छा। स्वर्गलोकेषु अपि बहवः, यथा एकस्यां पृथिव्यां कति देशाः सन्ति, अमेरिका अपि अस्ति, यूके अपि अस्ति, भारतमपि अस्ति, बहवः देशाः, भिन्न भिन्न वृत्तयः, भिन्न भिन्न स्वरूपं। भारततः अमेरिकां जनाः धनार्जनाय गच्छन्ति केचन खलु, केचन धनार्जनाय गच्छन्ति। किमर्थं? तत्र अधिकं किमपि तैः दृश्यते, अतः पृथ्वीलोकतः अन्यलोकं गच्छन्ति, तत्र किमपि अधिकं दृश्यते, तस्मात् गच्छन्ति। एवं सर्वेषां तत्र गतिः भवति। ततः तादृक् या विद्या अस्ति तस्याः विद्यायाः कृते सम्पूर्णं रहस्यं तस्यां मालायाम् अस्ति। माला द्वारा ज्ञानं प्राप्य तदनुसारं
किं श्रेष्ठं किम् उत्तमं कर्म किं प्राप्तव्यम् इति कर्मानुष्ठानं कृत्वा तदनुसारं तस्य गतिः भवति। अतः शृङ्का, शृङ्कायाः नामेव अस्ति माला, एकैका मणि तत्र योजिता अस्ति। अतः शृङ्का माला तस्य श्रुतिः इत्युक्ते तदेव श्रुतिः, शृङ्कायाः अर्थः श्रुतिः। श्रुतिः इत्युक्ते तद् शरणस्य मार्गं, भिन्न भिन्न लोक शरणस्य गतेः मार्गं दर्शयति। अतः श्रुति इति उच्यते। एवं तस्य तात्पर्यमस्ति। अवगतम् आचार्य, धन्यवादः। स्वामीजी, एकः प्रश्नः अस्ति। अद्य समयः नास्ति चेत् आगामि सप्ताहे पृच्छामि, चिन्ता नास्ति। वदतु। मम तु अस्ति। तर्हि अत्र योगक्षेम इत्युक्ते इहलौकिकविषयः, नो चेत् ज्ञानमयविषयः नास्ति एवं दत्तमस्ति। भगवद्गीतायां भगवान् उक्तवान् अस्ति योगक्षेमं वहाम्यहम्। अत्र पदयोः भेदः अस्ति वा महोदय? अर्थयोः भेदः नास्ति, नास्ति, समानमेव अस्ति। योगक्षेमः इत्युक्ते केवलम् इहलोकविषयः न, इहलोक परलोक विषयः सर्वः अपि अस्ति। अप्राप्तेः प्राप्तिः योगः, सामान्य व्याख्या अस्ति। योगसूत्रानुसारं, योगसूत्रानुसारं व्याख्या अप्राप्तेः प्राप्तिः योगः। अस्माभिः किम् उक्तं? वस्तूनाम् आकांक्षा तत्प्राप्ति विषयकं चिन्तनं तदर्थं प्रयासः इति योगः अस्ति। अर्थः स एव अप्राप्तेः प्राप्तिः योगः। अर्थात् तानि कर्माणि कृत्वा तत्सर्वं कृत्वा विषयं प्राप्नोति प्राप्नोति। इदानीं विषयः हस्तमागतः, प्राप्तं, यत् प्राप्तं तस्य रक्षणं करणीयं। तस्य रक्षणं करोति चेत् क्षेमः। प्राप्तस्य रक्षणम्, अप्राप्तेः प्राप्तिः योगः, प्राप्तस्य रक्षणं क्षेमः। इदानीं चिन्तयतु, भवती अस्ति, भवती जन्म प्राप्तवती, कर्म द्वारा जन्म प्राप्तम्। इदानीं जन्म प्राप्तं देहः अभवत्, अप्राप्तेः प्राप्तिः अभवत्। एषः देहः अप्राप्तः आसीत्, इच्छानुसृतं भवती कर्मानुसृतम् एकं देहं प्राप्तवती, प्राप्तिः अभवत्, योगः। इदानीम् एतस्य देहस्य रक्षणं करणीयं खलु? भोजनम् आवश्यकं, जलम् आवश्यकं। भोजनं कृत्वा अपि विटामिन्स् न्यूनमस्ति चेत् तदर्थं भिन्नं भोक्तव्यं। शीघ्रं भोजनद्वारा विटामिन्स् देहे शीघ्रम् एव न प्राप्यते, तस्मात् टेब्लेट् स्वीकरणीयं। तत्सर्वं रक्षणस्य उपायः अस्ति। देहः इति अप्राप्तस्य प्राप्तिः, एतस्य देहस्य रक्षणम् इति क्षेमः इति योगक्षेमः। भगवान् वदति भवतः योगक्षेमम् अहं वहामि। अन्यथा ईश्वरः वहति, परन्तु यदि ईश्वरः वहति इति वयं न चिन्तयामः, अतः वयं प्रयासं कुर्मः। वस्तुतः ईश्वरः एव वहति, परन्तु मनुष्यः किं चिन्तयति? न, मम रक्षणं सर्वम् अहमेव करोमि, अतः सः स्वयमेव तदर्थं प्रयासं करोति। यदि ईश्वरः सर्वं कुर्वन् अस्ति, मया किं करणीयमस्ति? ईश्वरः हस्तपादानां प्रदानं कृतवान् अस्ति, अतः हस्तौ पादौ किञ्चित् चालयामः, तावदेव मम कार्यम्। ईश्वरः ददाति, वस्तु अस्ति। अतः बहु प्रयासं कृत्वा अपि केचन बुभुक्षिताः भवन्ति, यतः तेषां नाम्ना अन्नम् उत्पन्नमेव नास्ति तद्दिनस्य, न प्राप्नोति भोजनं, किमपि करोतु। केषाञ्चन भाग्ये बहूनि अन्नानि सन्ति, यत्र कुत्रापि गच्छति, आगच्छतु भोजनं करोतु, किञ्चित् खादतु, बलात् भोजयति, तस्य अस्ति। एतदर्थमेव उदाहरणं दीयते। पुत्रः यदा, बालः यदा जन्म प्राप्नोति, तदा तस्य उदरस्य सामर्थ्यं पृथिव्याः अन्नं जीर्णीकर्तुं नास्ति खलु।
अतः अनुक्षणम् अन्नं दातुं न शक्यते तावदेव न गोक्षीरमपि जीर्णीकर्तुं तस्य सामर्थ्यं नास्ति। अतः ईश्वरः पुत्रजन्म अनन्तरम् एव मातुः स्तन्यं प्रददाति। क्षीरं तत्र स्थापयति भगवान् एव। यदि बालः यः अस्ति तस्य कृते ईश्वरः क्षीरं दत्तवान् अस्ति तर्हि तस्य तात्पर्यं किमस्ति? जन्मतः आरभ्य मृत्युपर्यन्तम् ईश्वरः अस्माकं सर्वेषां कृते स्थापितवान् एव अस्ति। अतः ईश्वरः वदति अहमेव योगक्षेमं वहामि भवतः देहस्य कृते अपि, अर्थात् भवतः कर्म स्वातन्त्र्यम् अस्ति, भवान् कर्म अनुसारं देहं प्राप्स्यति, परन्तु कर्म कर्तुं सामर्थ्यम् अहं दत्तवान् अस्मि। भवतः कानि कानि कर्माणि सन्ति तानि अहं कदापि न विस्मरामि। सर्वेषां कर्माणि ईश्वरः स्मरति। अतः प्रतिमनुष्यं कर्मभेदः अस्ति, तथापि सः स्वस्य एव कर्मणां फलं प्राप्नोति, न तु अन्यस्य। मोबाइल मध्ये कदाचित् अन्यस्य ध्वनिः आगच्छति, कुत्रचित् योजयामः कश्चन वदति, परन्तु अत्र किञ्चिदपि मिस्टेक् नास्ति, पर्फेक्ट् अस्ति, सः एव प्राप्नोति। एवं ईश्वरस्य व्यवस्था अस्ति। अतः ईश्वरः वदति योगक्षेमम् अहं वहामि, अहमेव वहामि। तथापि यदि भवान् मयि इदानीम् अस्ति, मयि मनः यदि भवतः अस्ति, तर्हि अहमेव वहामि इति विश्वासं करोतु। यद्यपि अहमेव वहामि, तथापि अहमेव वहामि इति विश्वासं करोतु। अतः योगक्षेमः इति तस्य अर्थः। धन्यवादः। स्पष्टं वा? स्पष्टम्। धन्यवादः स्वामीजी। ओम तर्हि मिलामः। धन्यवादः स्वामी। प्रणाम स्वामी जी। धन्यवादः। स्वामीजी। प्रणाम स्वामीजी। ओम ओम।